ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। दुर्गासूक्तम्। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन् दुरिताद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टां दुर्गान् देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय शय्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्न नावा तुरीतातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां वृदनाजिदगुं सहमान मुग्रमग्निगुं हुवेम परमात् सदस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामदेवो अति तुरिताद्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभैर्जुष्टमयुजो निषिक्तन् तवेन्द्र विष्णो रनुसञ्चरेम नाकस्य पृष्ठमभि संवसा नो वैष्णवील् लोक इह मादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। Again let us repeat. जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन् दुरिताद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टां दुर्गान् देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारया नव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवा तोकाय तनयाय शय्योः विश्वानिनो दुर्गः जातवेदस्। सिन्धुन्न नावा तुरीतातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां वृदनाजिदगुं सहमान मुग्रमग्निगुं हुवेम परमात् सदस्तात्। स नः पर्षदति दुर्गाणि विश्वा क्षामदेवो अति तुरिताद्यग्निः। प्रत्नोषिक मीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व। गोभेर्जुष्टमयुजो निषिक्तन् तवेन्द्र विष्णो रनुसञ्चरेम। नाकस्य पृष्ठमभि संवसा नो वैष्णवील् लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। Now let us try faster version. Okay. जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरिताद्यग्निः। तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टां दुर्गान् देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शय्योः। विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावातुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्य वितातनूनां वृदनाजिदघुं सहमानमुग्रमग्निगुं हुवेम परमात् सदस्तात्। स नः पर्षदति दुर्गाणि विश्वा क्षामदेवो अतितुरिताद्यग्निः। प्रत्नोषिकमीढ्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्ज सौभगमायजस्व। गोभेर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णो रनुसञ्चरेम। नाकस्य पृष्ठमभि संवसानो वैष्णवील्लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।